उन्मथ्य बोधकमलाकरमम्ब जाड्यस्तम्बेरमं मम मनोविपिने भ्रमन्तं कुण्ठीकुरुष्व तरसा कुटिलाग्रसीम्ना कामाक्षि तावककटाक्षमहाङ्कुशेन। उन्मथ्य धास् महाप्रणः बोधकमलाकरम् इस् अ काम्पौण्ड् वर्ड् धास् महाप्रणः अम्ब बोधकमलाकरमम्ब जाड्यस्तम्बेरमम् इस् अ काम्पौण्ड् वर्ड् मम मनोविपिने इस् अ काम्पौण्ड् वर्ड् भ्रमन्तं भा महाप्रणः उन्मथ्य बोधकमलाकरमम्ब जाड्यस्तम्बेरमं मम मनोविपिने भ्रमन्तं कुण्ठीकुरुष्व इस् अ काम्पौण्ड् वर्ड् ठा महाप्रणः तरसा कुटिलाग्रसीम्ना इस् अ काम्पौण्ड् वर्ड् कामाक्षि तावककटाक्षमहाङ्कुशेन इस् अ काम्पौण्ड् वर्ड् कुण्ठीकुरुष्व तरसा कुटिलाग्रसीम्ना कामाक्षि तावककटाक्षमहाङ्कुशेन। उन्मथ्यबोधकमलाकरमम्ब जाड्यस्तम्बेरमं मम मनोविपिने भ्रमन्तं कुण्ठीकुरुष्व तरसा कुटिलाग्रसीम्ना कामाक्षि तावककटाक्षमहाङ्कुशेन। उद्वेल्लितस्तबकितैर्ललितैर्विलासैः उत्थाय देवि तव गाढकटाक्षकुञ्जात् दूरं पलाययतु मोहमृगीकुलं मे कामाक्षि सत्वरमनुग्रहकेसरीन्द्रः। उद्वेल्लितस्तबकितैः इस् अ काम्पौण्ड् वर्ड् विसर्ग चेञ्जस् टु रेफा ललितैः उद्वेल्लितस्तबकितैर्ललितैः बिकास् ऑफ सन्धि विसर्ग चेञ्जस् टु रेफा अगेन् विलासैः ललितैर्विलासैः बिकास् ऑफ सन्धि उत्थाय द सेकेण्ड् थास् महाप्रणः देवि तव गाढकटाक्षकुञ्जात् इस् अ काम्पौण्ड् वर्ड् गाढ ढास् महाप्रणः उद्वेल्लितस्तबकितैर्ललितैर्विलासैः उत्थाय देवि तव गाढकटाक्षकुञ्जात् दूरं पलाययतु मोहमृगीकुलम् इस् अ काम्पौण्ड् वर्ड् मे कामाक्षि सत्वरम् अनुग्रहकेसरीन्द्रः इस् अ काम्पौण्ड् वर्ड् सत्वरमनुग्रहकेसरीन्द्रः दूरं पलाययतु मोहमृगीकुलं मे कामाक्षि सत्वरमनुग्रहकेसरीन्द्रः। उद्वेल्लितस्तबकितैर्ललितैर्विलासैः उत्थाय देवि तव गाढकटाक्षकुञ्जात् दूरं पलाययतु मोहमृगीकुलं मे कामाक्षि सत्वरमनुग्रहकेसरीन्द्रः।